श्री गुरुभ्यो नमः। सदाशिवसमारम्भां शंकराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वंदे गुरुपरंपराम्। उपस्थिताः सम्मान्याः बहवः विद्वांसः अत्र उपस्थिताः सन्ति। शुक्लमहोदयाः, अध्यक्षमहोदयाः, अन्येपि बहवः अन्तर्जालमाध्यमेन अस्यां संगोष्ठ्याम् उपस्थिताः। अद्य महान् प्रमोदावसरः अयं भवति यत् शङ्करशिक्षायतनेन विशिष्टम् एकं व्याख्यानम् आयोजितमस्ति। यत्र व्याख्यातारः भवन्ति अस्माकं विश्वविख्याताः अनेकबिरुदभाजः, बहुतरबिरुदभाजः, महामहोपाध्यायाः, आचार्याः, कृष्णमूर्तिशास्त्रिणः सन्ति व्याख्यातारः। अस्मिन् अवसरे अहमपि अत्र उपस्थाय कञ्चित् वाग्व्यापारं करोमि इति मम सौभाग्यम् अहं मन्ये। इयं व्याख्यानमाला अपि तादृशं महिमानं वहति यस्य हेतुर्वर्तते यं ग्रन्थम् अधिकृत्य इदानीं व्याख्यानं भविष्यति तस्य ग्रन्थस्य कर्तारः स्वनामधन्याः श्रीमन्तः मधुसूदन ओझाः महाभागाः। तेषाम् अलौकिक प्रतिभाशक्तिः सर्वेषां विस्मयावहा। येन ते वैदिकं वाङ्मयमेव आधारीकृत्य, आर्षं वाङ्मयम् आधारीकृत्य तादृशीः रचनाः अस्माकम् उपकाराय कृतवन्तः। यासां रचनानां गूढार्थस्य विश्लेषणार्थम् इदानीमपि महान्तः विद्वांसः प्रयत्नशीलाः सन्ति। तदुपरि अन्वेषणं, शोधकार्यम् इत्यादिकं कुर्वन्तः सन्ति। वस्तुतः एतस्य व्याख्यानस्य महत्त्वं तदीयं विषयम् आधारीकृत्यैव वर्तते इत्यत्र संशयः कोऽपि नास्ति। अहं तु एवं चिन्तयामि, यथा कालिदासेन महाकविना उक्तं रत्नं समागच्छतु काञ्चनेन इति, तया रीत्या अस्मिन् दिवसे एतस्य व्याख्यानस्य कर्तारः अस्माकम् आचार्याः, शास्त्रीपादाः उपस्थिताः इति एतत् सम्पन्नमिति। वस्तुगत्या अस्माकं व्याख्यातॄणां शास्त्रीपादानामपि तादृशं किञ्चित् महत्त्वम् अस्माभिः बहुभिः प्रत्यक्षदर्शिभिः अनुभूयते यत् अनितरसाधारणम् इति वक्तुं शक्यते। आचार्याः, शास्त्रीपादाः परम्परया वेदशास्त्रनिष्णाताः, न केवलं वेदशास्त्रनिष्णाताः किन्तु तस्मिन्नेव मार्गे स्वकीयं जीवनं यापयन्ति। अयमत्र विशेषः अस्ति। अस्माभिः सहैव स्थित्वा इदम् अनुभूयते यत् शास्त्रीपादानां वेदविषये अथ च महर्षिभिः तदनुकूलतया कल्पिते शास्त्रे यादृशी श्रद्धा वर्तते
सा श्रद्धा प्रत्यक्षीकर्तुं शक्यते एतेषां जीवनं यदि वयम् आलोचयामः। वस्तुगत्या एतेषां शास्त्रीपादानां जीवनमेव वेदमयम् इति अस्माभिः उच्यते चेत् इयम् अतिशयोक्तिः न भवेत्। प्रातः पंचवादन प्रभृति ब्राह्म मुहूर्ते एव एतेषां गृहे अस्माभिः वेदध्वनिः श्रोतुं शक्यते। बहवः वेद विषये जिज्ञासवः छात्राः विद्यार्थिनः स्वयं एतेषां गृहम् आगत्य वेदपाठं कुर्वन्ति, एतेषां सकाशात् वेदाध्ययनं कुर्वन्ति, वैदिकीं शिक्षां प्राप्नुवन्ति। महतः विस्मयस्य अयं विषयः वर्तते यद् अस्मिन् अपि काले एतेषां वैदिकम् आचरणं दृश्यते सर्वैः, अथ च एतेषाम् एव व्यक्तित्वं तादृशमस्ति येन प्रभाविताः अद्यतनाः अपि जनाः विकृतमपि वातावरणं तृणाय मत्वा वैदिकीं परंपरां जिज्ञासन्ते। तत्र जिज्ञासा भवति इत्येतदेव महान् विषयः इति अहं चिन्तयामि। यतः वेदरहस्यानाम् उद्घाटनं, शास्त्राणां तत्र संयोजनम् एतत् सर्वमपि सामान्यजनस्य कृते कृतिसाध्यं न भवति। आचार्याणां शास्त्रीपादानां महदेकं सौभाग्यमस्ति यत् काञ्ची कामकोटिपीठाधिपानां परमाचार्य प्रभृतीनां सर्वेषाम् आचार्याणाम् एते अनुग्रहास्पदीभूताः भवन्ति। वस्तुगत्या एतेषाम् उपरि इत्येव न, एतेषां परम्परायाम् एव जगद्गुरूणां कृपादृष्टिः अनवरतं स्यन्दमाना आर्द्रीकरोति एषा एतेषां परम्पराम् इति अहं चिन्तयामि। कापि तादृशी शास्त्रार्थ सभा नास्ति यस्यां सभायां शास्त्रीपादानाम् उपस्थितिः न भवति। यदि एतेषाम् अनुपस्थितौ काचन शास्त्रार्थसभा प्रचलति तर्हि विद्वांसः स्वयम् अनुभवन्ति तस्यां सभायां किञ्चिदिव न्यूनं किमप्यस्ति। एतेषां सन्निधौ प्रचाल्यमान सभायां सर्वेषां मनसः कश्चन प्रमोदातिशयः जायते। एतत्तु सर्वैः अनुभवितुं शक्यते। विशिष्य एतेषाम् ईदृशं यत् आचरणमस्ति तत्र अहम् इदमपि वक्तुम् इच्छामि यद् अत्र अप्रासंगिकं न भवेत् यत् आचार्याणाम् आचरणे सहभागिता वर्तते आचार्यान्याः श्रीमत्याः तेषां धर्मपत्न्याः तासाम् अपि अस्मिन् मार्गे यः विशिष्टः आदरः वर्तते सः अवश्यं श्लाघनीयः। किञ्चित् यदि आलोचयामः इदमपि अस्माभिः द्रष्टुं शक्यते यत् आचार्यान्याः अस्मिन् मार्गे या प्रेरणा अस्ति, शास्त्रीपादानां कार्येषु या सहभागिता अस्ति, सा यदि तुलनादृष्ट्या आलोच्यते तदा अधिका एव वर्तते इति अस्माभिरवगन्तुं शक्यते। वस्तुगत्या अस्माकं सर्वेषां कृते एते शास्त्रीपादाः आदर्शभूताः
इत्यत्र तु नास्ति विस्मयः। वयं सर्वेपि एतेषाम् एव आदर्शम् अनुसरन्तः अस्माकं जीवने साफल्यं प्राप्तुं यत् प्रयत्नवन्तः स्मः इति उक्तिः वस्तुगत्या सत्या इति अहं चिन्तयामि। एतैः महाभागैः अद्य महतां मधुसूदन ओझा महोदयानां ब्रह्मसूत्र भाष्य ग्रन्थम् आधारीकृत्य विशिष्टं प्रवचनं विधीयते इत्येतत् महत् सौभाग्यम् अहं मन्ये। वस्तुतः ब्रह्मसूत्राणाम् उपरि इतोपि नानाविधानि व्याख्यानानि उत्पद्यमानानि सन्ति, पूर्वमेव उत्पन्नानि सन्ति। न जाने कियतां व्याख्यानानाम् इमानि ब्रह्मसूत्राणि आस्पदी भविष्यन्ति इति। अनेन एकम् अस्माभिः अवगन्तुं शक्यते, ब्रह्मसूत्राणां विषयगाम्भीर्यं तादृशं यत् बहुभिः आचार्यैः विवरणं कृतम् अपि न पर्याप्तम् इति कृत्वा इतोपि व्याख्यानानि बहूनि अपेक्षन्ते एव इदानीमपि। तादृशान् अभिप्रायविशेषान् स्पष्टतया जनानां सम्मुखम् उपस्थापयितुं शास्त्रीपादानां यत् सामर्थ्यमस्ति तदपि अतुलनीयं वर्तते। अस्माभिः इदम् अवगन्तुं शक्यते, शास्त्रीपादानां प्रवचनानि कियन्ति जातानि इति केनापि गणयितुमेव न शक्यन्ते। तेषां प्रवचने यद्यपि शास्त्रीयः अतीव कठिनतरः विषयः भवेत्, तथापि तेषां विषयाणां यदा विवेचनं तेषां मुखात् वयं शृणुमः तदा अतीव स्वारस्येन हास्यपूर्ण रूपेण भाषणेन ते विशदीकुर्वन्ति। ये सामान्यजनाः अपि अवगन्तुं प्रभवन्ति तेषां व्याख्यानं। संस्कृत भाषया तेषां यत् प्रवचनमस्ति, इदं प्रवचनम् अस्माभिः एवं न चिन्तयितुं शक्यते यत् कृत्रिमम् इदं प्रवचनम् इति। कदाचित् एवं भवति, मातृभाषया यत् प्रवचनं तदपेक्षया अन्यया भाषया किञ्चित् कथनम् इति यदस्ति तत् श्रोतॄणां किञ्चित् भेदं मनसि आदधाति। मातृभाषया प्रवचनापेक्षया इतरभाषया प्रवचने ईषदिव कृत्रिमता कदाचित् प्रतिभायात्, परन्तु शास्त्रीपादानां तु मातृभाषा पितृभाषा संस्कृतम् इति अहं चिन्तयामि। यतः ईषदपि विकारः अत्र नैव अस्माभिः अवगन्तुं पार्यते। इदानीं वयं श्रोष्यामः तेषां व्याख्यानम् अपूर्वम् इति। विशिष्य च